ईशादष्टोत्तरशदा वेदान्तपठलाश्रयं मुक्तिकोपनिषद्वेद्यं रामचन्द्रपदं भजेत् ॐ पूर्णमदः पूर्णमिदं पूर्णाद् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यदे ॐ शान्ति शान्ति शान्तिः हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं अध शुक्लयजुर्वेदीयब्राह्मणभाग अन्तर्गत मुक्तिकोपनिषद्विध्यायः तदा हैनं श्रीरामचन्द्रं मारुदिः पप्रच्छ वा तत्सिद्धिः सिद्ध्या वा किं प्रयोजनमिति सहोवाच श्रीरामः पुरुषस्य कर्तृत्वा भोक्तृत्वा सुगदुक्का दिलक्षण अच्छा चित्ता धर्मा हा क्लेशरूप अत्वाद बद्धो भवदी तन निरोधन जीवन मुक्ति ही उपादिविनिर मुक्ता हा घड़ा देह मुक्ति ही जीवन मुक्ति विदेह मुक्तियोर अष्टोत्तरशधा उपनिषदः प्रमाणं कर्तृत्वादि दुःखनिवृत्तिद्वारा नित्यानन्द अवाप्तिप्रयोजनं भवति तत्पुरुषप्रयत्नसाध्यं भवति यथा पुत्रकामेष्टीनां पुत्रं वाणिज्यादीनां वित्तं ज्योतिष्टोमेन स्वर्गं तथा पुरुषप्रयत्नसाध्य वेदान्तश्रवणादि जनिता समाधीनां जीवन्मुक्त्यादिलाभो भवति सर्ववासनाक्षयाद् तत्लाभः लाभः अत्र श्लोको भवति उच्छास्त्रिदं शास्त्रिदं चेदि पौरुषं द्विविधं मधम् तदु शास्त्रमनर्थाय परमार्थाय शास्त्रिदं लोकवासनया जन्तोः शास्त्रवासनयापि च देहवासनया ज्ञानं यथावन्नैव जायते दिवितो वासना शुभा चैव शुभा च वासनौघेन शुद्धेन तत्र चेन्नसे तत्क्रमेणाश्रुतेनैव मामगं पदमाप्नुहिदशुभो भावाः त्वां योजयदि सङ्गणे प्राग्स्तौ ये द्य भवदा कपे शुभाशुभाभ्यां मार्गाभ्यां वहन्दिवासनासरि पौरुषेण प्रयत्नेन योजनीया शुभे पदी अशुभेषु समाविष्ट पौरुषेण प्रयत्नेन ग्राह्यभ्यासवशाद्यादि यदा वासनोदयं तथा अभ्यासस्य साफल्यं दिद्धित्वम् अमरिमर्धनः सन्दित्यामपि वृषं शुभामेव समाचरा शुभायां वासना वृद्धौ न दोषाय मरुत्सुता वासनाक्षय विज्ञानां मनो समकालं चिरभ्यस्ताः भवन्दि फलदा माता त्रयैवम समं यावन अध्यस्त्याच्छ पुनपुनह तावन्न पद सम्प्राप्तिहि भवत्य विसमाशदेहि एकैकशो एक निशी वृन्दे यद्यदे चिरमप्यलम तन्न सिद्धं प्रयच्छन्ति मन्दा सङ्कीर्तिता इव त्रिभिर् एते चिरभ्यस्तैः हृदयग्रन्थयो दृढाः निषङ्गमेव तृडन्तिः विसचेदाद्गुणा इव जन्मान्दशदव्यस्त

दुर्बुदः सम्यक् वासनायाति

नैष्कर्मेण तस्यार्थः तस्यार्थोऽसि न कर्मभिः न स साधना जापाभ्याम् मनः सन्त्यक्तवासनान् मौनान् दृदेनास्युत्तमम् पदम् वासनाहीनमपि एतद् चक्षुरादिन्द्रियं स्वतः प्रवर्तते बहिः स्वार्थे वासनामात्रकारोपनतिष्यसि दृग्दृव्येषु यदा पुनः एव पदधि तेषु धीरधिः मारुते चित्तसोद् उपत्यु परमाम् वासनम् मुनै विदुः दृढ अभ्यस्त पदार्थैः भावनादधि चञ्चलम्

शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम्